श्रीमते रामानुजाय नमः। तपस्वाध्यायनिरतं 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 तपस्वी वाग्विदां वरं तपस्वी वाग्विदां वरं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ नारदं परिपप्रच्छ नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं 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 कोऽन्वस्मिन् साम्प्रतं लोके कोऽन्वस्मिन् साम्प्रतं लोके कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् गुणवान् कश्च वीर्यवान् गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च धर्मज्ञश्च कृतज्ञश्च धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः सत्यवाक्यो दृढव्रतः सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः चारित्रेण च को युक्तः चारित्रेण च को युक्तः सर्वभूतेषु को हितः सर्वभूतेषु को हितः सर्वभूतेषु को हितः विद्वान् कः कः समर्थश्च विद्वान् कः कः समर्थश्च विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः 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 आत्मवान् को जितक्रोधः आत्मवान् को जितक्रोधः आत्मवान् को जितक्रोधः द्युतिमान् को न सूयकः द्युतिमान् को न सूयकः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च कस्य बिभ्यति देवाश्च कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे जातरोषस्य संयुगे जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् एतदिच्छाम्यहं श्रोतुम् एतदिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे परं कौतूहलं हि मे परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि महर्षे त्वं समर्थोऽसि महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरं ज्ञातुमेवं विधं नरं ज्ञातुमेवं विधं नरम्। श्रुत्वा चैतत्त्रिलोकज्ञो श्रुत्वा चैतत्त्रिलोकज्ञो श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकेर्नारदो वचः वाल्मीकेर्नारदो वचः वाल्मीकेर्नारदो वचः श्रूयतामिति चामन्त्र्य श्रूयतामिति चामन्त्र्य श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् प्रहृष्टो वाक्यमब्रवीत् प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव बहवो दुर्लभाश्चैव बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः ये त्वया कीर्तिता गुणाः ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा मुने वक्ष्याम्यहं बुद्ध्वा मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः तैर्युक्तः श्रूयतां नरः तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो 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 रामो नाम जनैः श्रुतः रामो नाम जनैः श्रुतः रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो नियतात्मा महावीर्यो नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी द्युतिमान् धृतिमान् वशी द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी बुद्धिमान् नीतिमान् वाग्मी। बुद्धिमान् नीतिमान् वाग्मी। श्रीमान् शत्रुनिबर्हणः। श्रीमान् शत्रुनिबर्हणः। श्रीमान् शत्रुनिबर्हणः। विपुलांसो महाबाहुः। विपुलांसो महाबाहुः। विपुलांसो महाबाहुः। कम्बुग्रीवो महाहनुः। कम्बुग्रीवो महाहनुः। कम्बुग्रीवो महाहनुः। महोरस्को महेश्वासो। महोरस्को महेश्वासो। महोरस्को महेश्वासो। गूढजत्रुररिन्दमः। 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 आजानुबाहुः सुशिराः। आजानुबाहुः सुशिराः। आजानुबाहुः सुशिराः। सुललाटः सुविक्रमः। सुललाटः सुविक्रमः। सुललाटः सुविक्रमः। समः समविभक्ताङ्गः। समः समविभक्ताङ्गः। समः समविभक्ताङ्गः। स्निग्धवर्णप्रतापवान्। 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 पीनवक्षा विशालाक्षः। पीनवक्षा विशालाक्षः। पीनवक्षा विशालाक्षः। लक्ष्मीवान् शुभलक्षणः। लक्ष्मीवान् शुभलक्षणः। लक्ष्मीवान् शुभलक्षणः। धर्मज्ञः सत्यसन्धश्च। धर्मज्ञः सत्यसन्धश्च। धर्मज्ञः सत्यसन्धश्च। प्रजानां च हिते रतः। प्रजानां च हिते रतः। प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः। यशस्वी ज्ञानसम्पन्नः। यशस्वी ज्ञानसम्पन्नः। शुचिर्वश्यः समाधिमान्। शुचिर्वश्यः समाधिमान्। शुचिर्वश्यः समाधिमान्। प्रजापति समश्रीमान्। प्रजापति समश्रीमान्। प्रजापति समश्रीमान्। धाता रिपुनिषूदनः। धाता रिपुनिषूदनः। धाता रिपुनिषूदनः। रक्षिता जीवलोकस्य। रक्षिता जीवलोकस्य। रक्षिता जीवलोकस्य। धर्मस्य परिरक्षिता। धर्मस्य परिरक्षिता। धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य। रक्षिता स्वस्य धर्मस्य। रक्षिता स्वस्य धर्मस्य। स्वजनस्य च रक्षिता। स्वजनस्य च रक्षिता। स्वजनस्य च रक्षिता। वेदवेदाङ्गतत्त्वज्ञो। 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 धनुर्वेदे च निष्ठितः। धनुर्वेदे च निष्ठितः। धनुर्वेदे च निष्ठितः। सर्वशास्त्रार्थतत्त्वज्ञः। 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 स्मृतिमान् प्रतिभानवान्। स्मृतिमान् प्रतिभानवान्। स्मृतिमान् प्रतिभानवान्। सर्वलोकप्रियः साधुः। सर्वलोकप्रियः साधुः। सर्वलोकप्रियः साधुः। अदीनात्मा विचक्षणः। अदीनात्मा विचक्षणः। अदीनात्मा विचक्षणः। सर्वदाभिगतः सद्भिः। सर्वदाभिगतः सद्भिः। सर्वदाभिगतः सद्भिः। समुद्र इव सिन्धुभिः। समुद्र इव सिन्धुभिः। समुद्र इव सिन्धुभिः। आर्यः सर्वसमश्चैव। आर्यः सर्वसमश्चैव। आर्यः सर्वसमश्चैव। सदैकप्रियदर्शनः। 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 स च सर्वगुणोपेतः। स च सर्वगुणोपेतः। स च सर्वगुणोपेतः। कौसल्यानन्दवर्धनः। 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 समुद्र इव गाम्भीर्ये। समुद्र इव गाम्भीर्ये। समुद्र इव गाम्भीर्ये। धैर्येण हिमवानिव। धैर्येण हिमवानिव। धैर्येण हिमवानिव। विष्णुना सदृशो वीर्ये। विष्णुना सदृशो वीर्ये। विष्णुना सदृशो वीर्ये। सोमवत्प्रियदर्शनः। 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 कालाग्निसदृशक्रोधे। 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 क्षमया पृथिवी समः। क्षमया पृथिवी समः। क्षमया पृथिवी समः। धनदेन समस्त्यागे। धनदेन समस्त्यागे। धनदेन समस्त्यागे। सत्ये धर्म इवापरः। सत्ये धर्म इवापरः। सत्ये धर्म इवापरः। तमेवं गुणसम्पन्नं। तमेवं गुणसम्पन्नं। तमेवं गुणसम्पन्नं। रामं सत्यपराक्रमं। रामं सत्यपराक्रमं। रामं सत्यपराक्रमं। ज्येष्ठं श्रेष्ठगुणैर्युक्तं। ज्येष्ठं श्रेष्ठगुणैर्युक्तं। ज्येष्ठं श्रेष्ठगुणैर्युक्तं। प्रियं दशरथसुतं। प्रियं दशरथसुतं। प्रियं दशरथसुतं। प्रकृतीनां हितैर्युक्तं। प्रकृतीनां हितैर्युक्तं। प्रकृतीनां हितैर्युक्तं। प्रकृतिप्रियकाम्यया। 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 यौवराज्येन संयोक्तुं। यौवराज्येन संयोक्तुं। यौवराज्येन संयोक्तुं। ऐच्छत्प्रीत्या महीपतिः। ऐच्छत्प्रीत्या महीपतिः। ऐच्छत्प्रीत्या महीपतिः। तस्याभिषेकसम्भारान्। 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 दृष्ट्वा भार्याथ कैकेयी। दृष्ट्वा भार्याथ कैकेयी। दृष्ट्वा भार्याथ कैकेयी। पूर्वं दत्तवरा देवी। पूर्वं दत्तवरा देवी। पूर्वं दत्तवरा देवी। वरमेण मयाचत। वरमेण मयाचत। वरमेण मयाचत। विवासनं च रामस्य। विवासनं च रामस्य। विवासनं च रामस्य। भरतस्याभिषेचनं। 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 ससत्यवचनाद् राजा। ससत्यवचनात् राजा। ससत्यवचनात् राजा। धर्मपाशेन संयुतः। धर्मपाशेन संयुतः। धर्मपाशेन संयुतः। विवासयामास सुतं। विवासयामास सुतं। विवासयामास सुतं। रामं दशरथप्रियं। रामं दशरथप्रियं। रामं दशरथप्रियं। स जगामवनं वीरः। स जगामवनं वीरः। स जगामवनं वीरः। प्रतिज्ञामनुपालयन्। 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 पितुर्वचननिर्देशात्। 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 कैकेय्या प्रियकारणात्। कैकेय्या प्रियकारणात्। कैकेय्या प्रियकारणात्। तं व्रजन्तं प्रियो भ्राता। तं व्रजन्तं प्रियो भ्राता। तं व्रजन्तं प्रियो भ्राता। लक्ष्मणोऽनुजगामः। लक्ष्मणो अनुजगामः। लक्ष्मणो अनुजगामः। स्नेहात् विनयसम्पन्नः। स्नेहात् विनयसम्पन्नः। स्नेहात् विनयसम्पन्नः। सुमित्रानन्दवर्धनः। सुमित्रानन्दवर्धनः। सुमित्रानन्दवर्धनः।